अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। मादकद्रव्यविरोधे अद्य प्रभृति शतसप्ताहात्मकं राष्ट्रव्यापि जनसहभागितापरम् अभियानं प्रवर्तितं स्यात्। प्रधानमन्त्री अद्य आभासीय माध्यमेन नशामुक्त युवा विकसित भारत संकल्प इत्याख्यस्य अभियानविशेषस्य समारम्भं कुर्यात्। ओडिशा राज्ये जलप्लवप्रकोपः प्रवर्तमानः। केरलम् इत्यत्रापि सततवृष्ट्या विनाशक्रमः। अनेके जनाः तत्र मृताः। ओडिशा, कर्नाटक, केरलम, दिल्ली, हरियाणा, पंजाब, उत्तरप्रदेश, उत्तराखंड, हिमाचल प्रदेश, जम्मू कश्मीर, गुजरात पूर्वोत्तरवर्ती राज्येषु च प्रभूततरवृष्टेः सञ्चेतना। उज्बेकिस्तान देशस्य विदेशमन्त्री सैदौ बख्तियार ओदिलोविच इत्यसौ अद्य प्रभृति भारतयात्रायाम्। असौ राष्ट्रपतिं द्रौपदी मुर्मुवर्यां, विदेशमन्त्रिणं डॉक्टर एस जयशंकर इत्येतं च सम्मिलेत्। वाणिज्यिकमञ्चगते कार्यक्रमविशेषे अपि स्यात् तदीया सहभागिता। पेरू देशस्य नाज्का नगरस्य बहिः पर्यटकविमानम् अभवत् दुर्घटनाग्रस्तम्। एतस्मिन् विमाने उपस्थिताः सर्वे अपि 13 जनाः मृताः। दुर्घटनायाः कारणविषये तावत् जायते अन्वेषणम्। अथ क्रीडावार्तासु राष्ट्रमण्डलक्रीडायां भारतीय मुष्टिक्रीडकैः 7 सुवर्णपदकानि 3 रजतपदकानि च विजितानि। एथलेटिक्स इत्येतत् सम्पृक्तस्पर्धायां गुरुवीरसिंहः अवाप्तवान् ऐतिहासिकं पदकद्वयम्। पदकसूच्यां तावत् भारतं साम्प्रतमागतं 4th स्थाने। साम्प्रतं वार्ताः विस्तृतीकृताः। सत्यपि युगपरिवर्तने विचारविशेषाः अनेकशताब्द्यवधिं यावत् राष्ट्रमार्गम् आलोकयन्तः लक्ष्यन्ते। स्वामी विवेकानन्दस्य जीवनं तदीयः सन्देशः च एवमेव अमृतत्वं स्वस्मिन् धारयतः। याभ्याम् आधारेण नैकवंशक्रमगताः जनाः आत्मविश्वासस्य सेवायाः राष्ट्रनिर्माणस्य च दिशि सर्वथा सत्प्रेरिताः भवन्ति इति। एतस्मिन्नेव क्रमे मैसूरुनगरे ऐतिहासिकरिक्थगतः अभिनवः आयामः वाप्तः, यदा प्रधानमन्त्री नरेन्द्र मोदी ह्यः तत्र विवेकस्मारकाख्यस्य स्वामी विवेकानन्द सांस्कृतिकयुवकेन्द्रस्य उद्घाटनं विहितवान्। वस्तुतः स्मारकम् एतत् न इतिहासमात्रमेव स्मारयेत्, प्रत्युत भारतस्य उज्ज्वलभविष्यं युवशक्तिसत्सङ्कल्पं च सर्वदिक्षु प्रसारयेत्। प्रधानमन्त्री नरेन्द्र मोदी ह्यः आन्ध्रप्रदेशस्य भोगपुरम् इत्यत्र सम्प्राप्य नवनिर्मितस्य अल्लूरी सीतारामराजू अन्ताराष्ट्रियविमानपत्तन इत्यस्य उद्घाटनम् अकरोत्। ततः प्रधानमन्त्री 18,000,कोटिसम्मितानां विविधविकासपरियोजनानाम् आधारशिलाम् अपि संस्थापितवान्। नूनमेतासां विकासपरियोजनानाम् आधारेण स्वर्णान्ध्रप्रदेशः विकसितभारतम् इत्येते लक्ष्ये प्रपूर्णे स्याताम्। मादकद्रव्यविरोधमालक्ष्य अद्य प्रभृति शतसप्ताहात्मकं राष्ट्रव्यापि जनसहभागितापरम् अभियानं प्रवर्तितं स्यात्। प्रधानमन्त्री अद्य आभासीय माध्यमेन नशामुक्त युवा विकसित भारत संकल्प इत्याख्यस्य अभियानविशेषस्य समारम्भं कुर्यात्। ध्यातव्यमस्ति यत् एतदभियानमाध्यमेन प्रतिसप्ताहं जनजागरणम् अवलम्ब्य अनेककार्यक्रमाणां समायोजनम् अपि स्यात्। प्रधानमन्त्रिणा अनतिचिरमेव संविभाजितस्य अध्यर्थनापरस्य वक्तव्यस्य अनन्तरं देशे सुवर्णक्रयणे न्यूनत्वमालक्षितमस्ति। वस्तुतः प्रधानमन्त्रिणः अनतिचिरमेव विशिष्टवक्तव्यस्य अनन्तरम् उपभोक्तृषु निवेशकेषु च स्पष्टः प्रभावः जातः। जनाः अधुना सुवर्णस्य स्थानं त्यक्त्वा अन्येषु निवेशविकल्पेषु प्रवृत्ताः दरीदृश्यन्ते। विशेषज्ञाः वदन्ति यत् शासकीयसङ्केतानुगुणमेवं परिवर्तनम् आलक्ष्यमाणमस्ति। जागतिकस्थितिं साम्प्रतिकीम् आधृत्य देशहितादिविषयं च तदनु आश्रित्य अपि प्रधानमन्त्रिणः वक्तव्यविशेषस्य सुवर्णक्रयणगताल्पताविषये एवं प्रभावः जातः इति प्रतिवेदनविशेषानुगुणं
स्पष्टः जातः। राष्ट्रीय सुरक्षा परामर्शकः अजीत डोभाल इत्यसौ वैषमः लोकमान्य तिलक राष्ट्रीय पुरस्कारेण ह्यः सम्मानितः जातः। राष्ट्रीय सुरक्षा सम्बद्धानि विशिष्य आतंकवाद विरोधीनि अभियानानि आलक्ष्य अजीत डोभाल इत्येतस्य सत्कारस्वरूपं किं वा लोकमान्य तिलक राष्ट्रीय पुरस्काररूपम् अलङ्करणं हि एतत् संसिद्धम् इति सर्वथा स्वीकर्तुं शक्यम्। केन्द्रीय गृहमन्त्रिणा अमितशाहेन ह्यः पुणेनगरे आयोजिते कार्यक्रमे विशेषे एतेन अलङ्करणेन असौ सभाजितः। कार्यक्रमे एतस्मिन् महाराष्ट्रस्य मुख्यमन्त्री देवेन्द्र फडणवीसः, उपमुख्यमन्त्री एकनाथ शिन्देः अथ अन्ये अपि अनेक गणमान्यजनाः उपस्थिताः आसन्। ओडिशाराज्ये जलप्लवप्रकोपः सततं प्रवर्तमानः एव। केरलम् इत्यत्र अपि सततवृष्ट्या विनाशक्रमः आलक्ष्यमाणः, यत्र अनेके जनाः मृताः अपि। ओडिशा, कर्नाटक, केरलम, दिल्ली, हरियाणा, पंजाबोत्तरप्रदेशोत्तराखण्ड, हिमाचलप्रदेश, जम्मूकश्मीर, गुजरात, पूर्वोत्तरवर्ति राज्येषु प्रभूततरवृष्टेः तावत् भारतीय ऋतुविज्ञानविभागेन तावत् सञ्चेतनास्वरूपेण प्रकाशिता अस्ति। संस्कृतिमन्त्रालयेन सद्यः एव आयोजितायां नेशनल डिजिटाइजेशन ड्राइव इति शीर्षकसमन्वितायां कार्यशालायां केन्द्रीय संस्कृतिपर्यटनमन्त्री गजेन्द्र सिंह शेखावतः ज्ञानभारतम् इत्येतेन राष्ट्रीय पाण्डुलिपि सर्वेक्षणेन सम्बद्धं दलम् अभिनन्दितवान्। तेन उक्तं यत् अभियानमेतद् अस्माकं प्राचीनज्ञानपरम्परायाः संरक्षणार्थं महीयान् प्रयासः अस्ति इति। हमने सोचा था कि हम मैन्युस्क्रिप्ट्स को आइडेंटिफाई करेंगे तो 1 करोड़ का आंकड़ा कठिन लगता था, लेकिन अब जब हम 1 करोड़ के उस आंकड़े को पार कर चुके हैं, तब उस 1 करोड़ के आंकड़े को डिजिटाइज करना उससे बड़ी चुनौती है, एवरेस्ट के पर चढ़ने के जैसा है। और फिर उसको पब्लिक डोमेन में लाना, उसको कंप्यूटर रीडेबल फॉर्मेट में लेकर के आना, ये उससे भी शायद चांद पर जाने की जितनी बड़ी चुनौती है। लेकिन जब फाउंडेशन स्ट्रांग होती है और टीम कमिटेड होती है, तब निश्चित रूप से इस तरह की सफलता प्राप्त की जा सकती है। हम पहला पड़ाव पूरा कर चुके हैं। एतस्यामेव कार्यशालायां तावत् संस्कृतिमन्त्रालयगतः सचिवः विवेकाग्रवालः अपि ज्ञानभारतम् इत्येतस्य राष्ट्रीय पाण्डुलिपि सर्वेक्षणस्य विषये विस्तरेण जागतिक पाण्डुलिपिस्थिति विषये स्पष्टीकृतवान्। हमने ये सोचा था कि करीब 1 करोड़ मैन्युस्क्रिप्ट्स हमें मिलेंगी पूरे देश भर में। हमें 2.25 करोड़ मैन्युस्क्रिप्ट्स की जानकारी मिली, जिसमें से करीब 2.25 करोड़ मैन्युस्क्रिप्ट्स की जानकारी ऑलरेडी पोर्टल में 1 करोड़ 22 लाख की जानकारी आ गई है। और जैसे जैसे वेरिफिकेशन होता जा रहा है, हो सकता है कि हम वास्तविक तौर पर 1.5 करोड़, 2.25 करोड़, 2 करोड़ मैन्युस्क्रिप्ट्स तक संख्या में पहुंच जाएंगे, जो केवल भारत में उपलब्ध मैन्युस्क्रिप्ट्स हैं। इसके अलावा जो विश्व में हमारी बिखरी हुई धरोहर है, उसको भी हम संजोने का प्रयास कर रहे हैं। तो जो लंदन की बॉडलिन लाइब्रेरी है, या जो फ्रांस में पेरिस में बिब्लियोथेक नेशनल है, या जो अन्य संस्थाएं हैं जहां पे भारतीय पांडुलिपियां हैं, उनसे भी अब हम MOUs करके संपर्क कर रहे हैं। तो ये एक पहलू काम का हमने प्रारंभ किया, जिसमें काफी हमें सफलता मिली। उज्बेकिस्तानदेशस्य विदेशमन्त्री सैदेव बख्तियार ओदिलोविच इत्यसौ अद्य प्रभृति भारतयात्रायां भवेत्। असौ राष्ट्रपतिं द्रौपदी मुर्मुवर्यां, विदेशमन्त्रिणं डॉ एस जयशंकर इत्येतं च सम्मिलेत्। असौ वाणिज्यिकमञ्चगते कार्यक्रमे विशेषे अपि सहभागी स्यात् इति ध्यातव्यतथ्यम्। पेरूदेशस्य नाज़्का नगरस्य बहिः पर्यटकविमानं दुर्घटनाग्रस्तम् अभवत्। एतस्मिन् विमाने तावत् उपस्थिताः सर्वे अपि 13 जनाः मृताः जाताः। साम्प्रतं दुर्घटनायाः कारणविषये सततम् अन्वेषणं तत्र जायमानम्। तैलोद्योगसमवायैः व्यवसायकर्तृभ्यः सुखकरी वार्ता प्रदत्ता अस्ति। वस्तुतः सम्प्रति तैलोद्योगसमवायैः वातिभाण्डानां मूल्ये अपचितिः विहिता अस्ति। ध्यातव्यमस्ति यत् ह्यः प्रभृति प्रवर्तितमूल्यानुसारं दिल्ल्यां 90 किलोग्राम परिमितस्य व्यावसायिकवातिभाण्डस्य मूल्ये 2,200 रूप्यकाणां न्यूनता जाता। अपरत्र कोलकातानगरे व्यावसायिकवातिभाण्डस्य मूल्ये तु 9,200 रूप्यकमिता अपचितिः जाता अस्ति।
एवं सातत्येन द्वितीये मासे सञ्जातया एतया अपचित्या वसतिगृहाणाम् उपाहारगृहाणाम् अथ च अन्यव्यावसायिकप्रतिष्ठानानां परिचालनव्यये अपि कथञ्चित् अपचितिः सम्प्रति सम्भाव्यमाना अस्ति। इतः पूर्वं जुलै मासे अपि तैलोद्योगसमवायैः व्यावसायिकवातिभाण्डानां मूल्ये अपचितिः विहिता आसीत्। तावत् गृहगतोपयोगिवातिभाण्डानां मूल्ये न किमपि परिवर्तनं जातमस्ति इति ध्यातव्यं तथ्यम्। एषु दिवसेषु पाकिस्तानाधिकृतकश्मीरे पाकिस्तानस्य दमनकारी नीतिकारणात् तत्रत्या जनता सर्वथा सन्त्रस्ता लक्ष्यमाणा। वस्तुतः गतदिवसेषु तत्र निर्वाचनविरोधमालक्ष्य मार्गेषु आगतानां जनानाम् अथ तत्रत्य सुरक्षाबलानां मध्ये हिंसकसङ्घट्टप्रकरणमपि जातम्। एतस्मात् कारणात् तत्र सम्पूर्णे अपि क्षेत्रे चिन्तनीया स्थितिः अनुभूयमाना अस्ति। वस्तुतः दमनस्य अथ मानवाधिकारोल्लङ्घनस्य च आरोपक्रमे पाकिस्तानाय समस्या इतोपि वर्धमाना एव अस्ति, यतः सम्प्रति पाकिस्तानाधिकृतकश्मीरतः बलूचिस्तान्, खैबर पख्तूनख्वा इत्येते क्षेत्रे यावदपि जनविरोधः ततः तद्दमनं च पाकिस्तानप्रशासनपक्षतः सततम् आलक्ष्यमाणमस्ति। राष्ट्रमण्डलक्रीडायां भारतीयमुष्टिक्रीडकैः 7 सुवर्णपदकानि अथ 3 रजतपदकानि अपि विजितानि सन्ति। एथलेटिक्स् इत्येतत् सम्पृक्तस्पर्धायां तावत् गुलवीरसिंहः ऐतिहासिकं पदकद्वयम् अवाप्तवान्। साम्प्रतं पदकसूच्यां भारतं चतुर्थस्थाने आगतमस्ति इति विशेषः। संस्कृतानुरागिजनान् वार्तावलीवीक्षकान् वा वयं संस्मारयामः यत् ह्यः प्रसारितस्य वार्तावल्याः 9 पुनः प्रसारणम् अद्य प्रातः 7 वादने जायेत इति पश्यन्तु कार्यक्रमेण सम्बद्धम् एतत् प्रचारचलच्चित्रम्। अक्षरगन्धुकं केवलं क्रीडा न अपि तु शिक्षायाः नूतनमार्गः अस्ति। अस्य मुख्यलक्ष्यं संस्कृताध्ययनं शोचनं सरलम् अनुभवात्मकं च कर्तुम् अस्ति। विभिन्न भागैः संवलितां वार्तावलीं पश्यन्तु शनिवासरे सायं 7:30 वादने अथ रविवासरे प्रातः 7 वादने। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।